सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। विदुषी द्रवमयी। ऊनविंशशतकस्य मध्यभागे असमराज्ये कृष्णनगरजनपदे चण्डीचरणतर्कालङ्कारः नाम विद्वान् आसीत्। सः गृहे एव छात्रान् अध्यापयति स्म। तस्य पुत्री द्रवमयी। बाल्ये एव विवाहिता सती सा अचिरात् एव पतिविहीना अभवत्। अनन्यगतिकतया तया पितुः गृहं प्रति आगतम्। बाल्ये एव सा संस्कृताध्ययने प्रवृत्ता। पतिवियोगस्य अनन्तरं पितुः गृहम् आश्रितवती सा पितुः सकाशात् अध्ययनम् अनुवर्तितवती। व्याकरणकाव्यालङ्कारादिकं, न्यायं, धर्मशास्त्राणि, रामायणमहाभारतादिकं च अधीत्य अल्पे एव वयसि सा अपूर्वं पाण्डित्यं प्राप्तवती। गच्छता कालेन तस्याः पिता वार्धक्यं प्राप्नोत्। वार्धक्यस्य अस्वास्थ्यस्य च कारणतः सः प्रतिदिनम् अध्यापने कष्टम् अनुभवति स्म। 20 छात्राः तस्य गृहे वसन्तः पठन्ति स्म। किन्तु समस्या नाम एतेषाम् अध्यापनं कथम् इति। कदाचित् चण्डीचरणवर्यः पुत्रीं सविषादम् अवदत्। अहम् एतत् गुरुकुलं पिधातुम् इच्छामि। किमर्थं गुरुकुलपिधानं चिन्त्यते? आश्चर्येण पृष्टवती द्रवमयी। अन्यत् किं वा कुर्याम्? अस्वास्थ्यकारणतः येषु दिनेषु अहम् अध्यापयितुं नार्हामि एव। अत्र वसतां छात्राणां जीवनं व्यर्थतया यापितुं न भवेत् ननु। अतः अन्यत् गुरुकुलं प्रति एतेषां प्रेषणं चिन्तयन् अस्मि। ताता, गुरुकुलस्य पिधानं मास्तु सर्वथा। अध्यापनव्यवस्थायाम् असत्यं यदि भवान् अनुमन्येत तर्हि अहम् अध्यापनं करिष्यामि। भवती इति साश्चर्यं वदन् मौनम् आश्रितवान् चण्डीचरणवर्यः। क्षणानन्तरं सः अचिन्तयत्, मम पुत्र्या किमर्थं न अध्याप्येत? तस्याः शास्त्रपाण्डित्यं तु उत्कृष्टमस्ति। साम्प्रदायिकाः विधवया क्रियमाणम् अध्यापनं न अनुमन्येरन्। किन्तु गुणाः पूजास्थानं गुणिषु न च लिङ्गं न च वयः इत्येतत् न विस्मृतव्यम् अस्माभिः। अतः इतः परम् एषा एव अध्यापनकार्ये नियोक्तव्या इति। अनन्तरदिनतः द्रवमयी एव अध्यापनम् आरब्धवती। तस्याः अध्यापनकौशलं दृष्ट्वा सन्तृप्तः चण्डीचरणः अचिरात् एव परं धाम श्रुतवान्। इदानीं गुरुकुलस्य समग्रः भारः द्रवमय्या एव ओढव्यः अभवत्। सा तत् उत्तरदायित्वं सम्यक् एव निर्वह्य गुरुकुलस्य गौरवं वर्धितवती। विद्वद्गोष्ठीषु भागं वहन्ती सा महतीं ख्यातिमपि प्राप्नोत्।